देवताभ्यो नमः, स्थानदेवताभ्यो नमः, सर्वेभ्यो देवेभ्यो नमः, सर्वेभ्यो सन्तेभ्यो नमः, सर्वेभ्यो तीर्थेभ्यो नमः। ऋद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णक लम्बोदरश्च विघ्नो विघ्ननाशो विनायक धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजानन द्वादशैतानि नामानि य पठे शृणुयादपि विद्यारम्भविवाहे च प्रवेशे निर्गमेस्तथा सङ्ग्रामे सङ्कटश्चैव विघ्नतश्च न जायते। शुक्लाम्बरं धरं देवं शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्याये सर्वविघ्नोपशान्तये अभिसिद्धार्थसिद्ध्यार्थं पूजितो य सुरासुरे सर्वविघ्नहर तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये मा शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते। विश्वेशं माधवं दुण्डे दण्डपाणिं च भैरवं वन्दे काशीं गुहा गङ्गा भवानी मणिकर्णिका। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। अन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु ममात्मानां परिपुण्यानां जगन्नाथाय ते नमः। गुरुचरण देवाय नमः। एतते मन्त्रपुष्पं समर्पयामि। स्वस्ति संकल्पं निधानहम्।